రుచికృత పితృస్తోత్రం 1. రుచిరువాచ నమస్యేహం పితॄన్ భక్త్యా ఏ వసంత్యాదిదేవతాః దేవైరపి తర్ప్యంతే తే శ్రాద్ధేషు స్వదోత్తరైః. నమస్యేహం పితॄన్ స్వర్గే ఏ తర్ప్యంతే మహర్షిభిః శ్రాద్ధైర్మానోభ్యైర్భక్త్యా భుక్తిముక్తిభవిష్యుభిః. నమస్యేహం పితॄన్ స్వర్గే సిద్ధాః సంతర్పయంతి యాన్ శ్రాద్ధేషు దివ్యైః सकलैरूपहारैरनुत्तमैः. नमस्येऽहं पितॄन् भक्त्या येर्च्यन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छिद्भक्तिर्रुधिर्यान्तिकीं पराम्. नमस्येऽहं पितॄन् मर्त्ये रच्यन्ते भुवि सदा श्राद्धेषु श्रद्धयाभीष्टलोकपुष्टिप्रदायिनः. नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि सदा वाञ्छिताभीष्टलाभाय प्राजाप्रत्यप्रदायिनः. नमस्येऽहं पितॄन् ये वै तर्प्यन्ते रण्यवासिभिः वन्यैः श्राद्धैर्यथाहारैस्तपोनिधूतकल्मषैः. नमस्येऽहं पितॄन् विप्रैर्नष्टैर्कैर्धर्मचारिभिः ये संयतात्माभिर्नित्यं तप्यन्ते समाधिभिः. नमस्येऽहं पितॄन् श्राद्धै राजान्यास्तर्पर्यन्ति यान् काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान्. नमस्येऽहं पितॄन् वैश्यैरच्यन्ते भुवि सदा स्वकर्माभिरैर्नित्यं पुष्पधूपान्नवारिभिः. नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तप्यन्ते जगत्कृत्स्रं नाम्ना ख्यातः सुकालिनः. नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः सन्तप्यन्ते सुधाहारस्यक्तदम्बमदैः सदा. नमस्येऽहं पितॄन् श्राद्धे रच्यन्ते ये रसातले भोगैरशेषैर्विधिवन्नागैः कामानभीप्सुभिः. नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मत्र भोगसम्पत्समन्वितैः. पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोके तमहितले वा तथान्तरिक्षे च सुरारिपूज्यास्ते मे प्रतीक्षन्तु मनोपनीतं. पितॄन्नमस्ये परमार्थभूता ये वै विमाने विवसन्त्यमूर्ताः यजन्ति यानस्थमलैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून्. पितॄन्नमस्ये दिवि ये च मूर्ताः स्वदाभुजः काम्यफलाभिसन्धौ प्रधानशक्ताः सकलेप्सितानां विमुक्तिदायेन संहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्. सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृणानि सोमस्य ये रश्मिषेषु येऽर्कबिम्बे श्लुके विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु. येषां हुतेग्रौ हविषा च तृप्तिर्ये भुज्यते विप्रशरीरसंस्थाः ये पिण्डदानेन मृदुं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः. ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवयैः सम्प्रीणितास्ते मुदमुत्रयान्तु. कव्यान्यशेषानि च यान्याभीष्टान् यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाबुभोज्येषु मया कृतेषु. दिने दिने ये प्रतिगृह्णतेर्चां मासान्तपूजा भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूजाः प्रयान्तु ते मे पितरोऽत्र तुष्टिं. पूज्याद्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाता नीलाप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धधूपाम्बुभोज्यादिनिवेदनेन तथा गृहोमेन च यान्ति तृप्तिं. सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्णा वितृप्तिहेतो रश्रन्ति कव्यानि शुभाह्यतानि. तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः. रक्षांसि भूतान् सुरास्ततोग्रा
निर्नाशयन्तु त्वविषं प्रजानाम् आद्याः सुराणाम् अमरेश पूज्या स्तुत्यं तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्रे स्वात्ता बहिर्षद आज्यपाः सोमपास्तदा व्रजन्तु तृप्ते श्राद्धेऽस्मिन् पितरस्पर्पिता मया अग्रिस्वाताः पितृगणाः प्राचीं रक्षन्तु मे दिशं तथा बहिर्षदः पान्तु यां मे पितरः सदा प्रतीचीमाज्यापास्तद्वदीचीमपि सोमपाः रक्षो भूतपिशाच्येभ्यस्तथैवासुरदोषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वभुगाराध्यो धर्मोधन्यः शुभाननः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरनगः षडिमे ते गणाः स्मृताः वरो वरेण्यो वरदस्तुष्टितः पुष्टिदस्तदा विश्वपाता तदा दाता सप्तैते च गणाः स्मृताः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तथैवैते पितॄणां पापनाशनाः सुखदो धनदश्चान्त्यो धर्मदोन्यश्च भूतिदः पितॄणां कथ्यते चैव तथा गणश्च चतुष्टयम् एका त्रिशक्ति पितृणा ये व्याप्तमखिलं जगत् त एवात्र पितृगणास्तुष्यन्तु च महामदाहितम् इति श्रीगरुडपुराणे ऊननवतितमोऽध्याये रुचिकृतपितृस्तोत्रम्।